नमस्कारः। ईपीजी पाठशालायां भवतः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थाने ज्योतिषशास्त्रे सहायकाचार्यः अस्मि। सम्प्रति वास्तुशास्त्रस्य परिचयविषये किञ्चित् ज्ञानं कुर्मः। वसन्ति प्राणिनो यत्र तद्वास्तु इति निर्वचनात् यस्मिन् शास्त्रे गृह, मंदिर, आराम, वापि, प्रासाद, तडागादीनां निर्माणविधिः, कालः, तत् विविधभेदाश्च निरूप्यन्ते तद्वास्तुशास्त्रम् इति। कस्यचिदपि शास्त्रस्य सम्यक् ज्ञानाय तस्य मूलम् अस्माभिः नूनमेव ज्ञेयम्, येन तच्छास्त्रस्य उत्पत्तिपल्लवनादिज्ञानं स्फुटं भवति। पाठ्यांशेऽस्मिन् वास्तुशास्त्रस्य ऐतिह्यपरम्परायाः वर्णनं क्रियते, येन शास्त्रस्यास्य वैदिकसाहित्ये पौराणिकसाहित्ये च किं स्वरूपम् इति स्फुटतया अवगन्तुं शक्यते। कथम् अस्य शास्त्रस्य स्वतन्त्रतया ग्रन्थाः निर्मिताः, के च आचार्याः इति सर्वम् अस्मिन् पाठ्यांशे भवन्तः पठिष्यन्ति, ज्ञास्यन्ति च। पाठ्यांशेऽस्मिन् आदौ वास्तुशास्त्रस्य मूलं विचार्यते। अन्यशास्त्रवद् वास्तुशास्त्रस्यापि वेदेषु एव मूलम् उपलभ्यते। अथर्ववेदे तु न केवलं वास्तुशास्त्रस्य स्वरूपम् अवगम्यते, प्रत्युत शालायाः स्वरूपमपि तत्र अस्माभिः द्रष्टुं शक्यते। गृह्यसूत्रे तु वास्तुशास्त्रीयशालानां विशिष्य प्राकारस्तम्भादीनां स्फुटतया वर्णनं विद्यते। ततः रामायण, महाभारत, पुराणादिषु वास्तुशास्त्रीयतत्त्वानि कथं स्फुटतया निरूपितानि सन्ति तस्यामपि ज्ञानम् अस्मिन् पाठ्यांशे भविष्यति। ततः वराहमिहिरस्य बृहत्संहितायां वास्तुशास्त्रस्य किं स्वरूपम् इत्यस्यापि संक्षिप्ततया उल्लेखः अस्मिन्नेव पाठ्यांशे भविष्यति। ततः वास्तुशास्त्रीयाणां स्वतन्त्रग्रन्थानां यथा विश्वकर्मवास्तुप्रकाश, मयमत, मानसाराणां विषयाः अपि अत्र संक्षिप्ततया उपस्थाप्यन्ते। विश्वकर्मवास्तुप्रकाशस्यापि विषयाः अत्र संक्षिप्ततया उल्लिख्यन्ते च। वास्तुशब्दविमर्शः। वस् धातोः निष्पन्नोऽयं वास्तु इति शब्दः निवासस्थानम् इति अमुम् अर्थं द्योतयति। अनेन मनुष्याणां, पक्षीणां, जलचराणां, जन्तूनां वा निवासस्थानं वास्तु इति वक्तुं शक्यते। इत्थं वासयोग्या भूमिः, गृहकरणयोग्या भूमिः वा वास्तु इति वक्तुं शक्यते। तथा हि अमरकोशे वेश्मभूर्वास्तुरस्त्रियाम् इति। ऋग्वेदे वास्तुशब्दः भवनाय, गृहाय वा प्रयुक्तो दृश्यते। तद्यथा वास्तोष्पते प्रति जानीह्यस्मान् स्वावेशो अनमीवे भवानः यत् त्वे महे प्रति तन्नो जुहस्व शं नो भवं द्विपदे शं चतुष्पदे इति। वास्तुशास्त्रीयग्रन्थेषु वास्तु इति शब्दस्य अतिविशदतया अर्थम् आदाय वास्तुशास्त्रस्य अतिव्यापकत्वं प्रतिपादितम्। विश्वकर्मा स्वकीये विश्वकर्मवास्तुशास्त्रे वास्तुसंज्ञाम् एवम् उवाच। देवतानां नराणां च गजगोवाजिनामपि निवासभूमिशिल्पज्ञैः वास्तुसंज्ञमुदीरितम्। तथा हि मानसारे तैतिलाश्च नराश्चैव यस्मिन् यस्मिन् परिस्थिताः तद्वस्तु सूरिभिः प्रोक्तं तथा वै वक्ष्यतेऽधुना। न केवलं निवासस्थानस्य वास्तु इति संज्ञा उच्यते, अपि तु गृहादिनिर्माणाय प्रयुक्तानां वस्तूनाम् इष्टिका, शिला, वृक्ष, कीलकादीनामपि वास्तु इति संज्ञा अभिधीयते विश्वकर्मणा। तद्यथा इष्टिका च शिलादारुरयः कीलादयोऽप्यमे वास्तुकर्मणि चान्यत्र वास्तुसंज्ञमुदीरितम्। मानसारेऽपि हर्म्य, प्रासाद, यावन्पर्यङ्कादयः वास्तुसंज्ञया परिगणिताः सन्ति। कौटिल्यस्तु अर्थशास्त्रे एतान् वास्तु इति पदेन कथयामास। गृहं क्षेत्रम् आरामः सेतुबन्धस्तटाकमाधारो वा वास्तुः इति। इत्थं विश्वकर्मवास्तुशास्त्र, मयमत, मानसारप्रभृति स्वतन्त्राणां वास्तुशास्त्रीयग्रन्थानाम् अवलोकनेन इदं सुस्पष्टं भवति यत् विस्तरेण वास्तु इति पदात् न केवलं गृहस्यैव ग्रहणं भवति, अपि तु राजभवन, प्रासाद, ग्राम, नगर, रथ्या, मार्ग, प्राकार,
परिखा मंदिर मंडप कूप वापी तडागादीनाम् अपि अंतर्भावः क्रियते। किन्तु कालक्रमवशात् वास्तु इत्यस्य अर्थः भोजराजेन इतोपि विशदीकृतः। तेन पुर देश पृथ्वीनामपि विचारः वास्तुशास्त्रान्तर्गत एव प्रतिपादितः। तद्यथा दशः पुरं निवासश्च सभावेश्मासनानि च यदीदृशम् अन्यच्च तत्तच्छ्रेयस्करं मतं वास्तुशास्त्रादृते तस्य न स्याल्लक्षणनिश्चयः तस्माल्लोकस्य कृपया शास्त्रमेतदुदीर्यते। इत्थं भारतीयवास्तुशास्त्रस्य प्रतिपाद्यविषयः भूमण्डलपर्यवसायी वर्तते, न तु केवलं भवनावधिकः। वैदिकसाहित्ये वास्तुस्वरूपम्। ऋग्वेदे निवासस्थानस्य कृते गृहम् इति शब्दः प्रयुक्तः। सुवर्णं गृहे ते इति ऋक्। निवासस्थानाय बहवः शब्दाः वेदेषु लभ्यन्ते, यथा दमः, गयः, धामन्, सदस्, आयतनं, क्षयम्, ओकस्, निवेशनं, वेश्म इत्यादि। ऋग्वेदस्य अयं मन्त्रः तथाविधगृहस्य निर्माणं निर्दिशति यस्मिन् प्रभूततया सूर्यरश्मयः प्रविष्टाः स्युः। तां वा वास्तून्युष्मससि गमध्ये यत्र गावे भूरि शृङ्गा अयासः इति। अथर्ववेदे द्वे शालासूक्ते स्तः, ययोः वैदिककालिकस्य गृहनिर्माणस्य विवरणमुपलभ्यते। एकस्मिन् सूक्ते प्रथमः मन्त्रः एवं निर्दिशति यत् इहैव ध्रुवा प्रतितिष्ठ शालेष्वावती गोमतीं सुनृतावती ऊर्जस्वती घृतवती पयस्वत्युच्छयस्व महते सौभगाय इति। गृहे द्वाराणि, कोणाः, कक्षाश्च परस्परं सम्मुखाः भवितव्याः। शाला समचतुरस्रा दृढबन्धा एवं वातानुकूला स्यात्। अपरस्मिन् मन्त्रे ऋषिः शालां प्रार्थयति यत् त्वम् अश्वगोभिः परिपूर्णा दुग्धघृतजलादिभिः आप्यायिता स्याः। अथर्ववेदे एकस्मिन् मन्त्रे चतुश्शालगृहस्य सङ्केतोऽपि अस्ति। तद्यथा हविर्धानमग्निशालं पत्नीनां सदनं सदः सदो देवानामसि देविशाले इति। एतानि चत्वारि प्रकोष्ठानि क्रमशः हविर्धानम्, अग्निशालं, पत्नीसदनं, देवसदस् वर्तन्ते। हविर्धानमित्याख्ये प्रकोष्ठे याज्ञिककर्मणि प्रयुक्तानां वस्तूनां विविधसामग्रीणां च सङ्कलनं क्रियते स्म। अग्निशालायां गार्हपत्याग्नेः आधानं क्रियते स्म। पत्नीसदने स्त्रीणां वधूनां वा निवास आसीत्। एवं देवसदसि अतिथीनाम् अन्येषां च स्वागतं वासादिव्यवस्था क्रियते स्म। बहुशालेयभवनानामपि उल्लेखः अथर्ववेदे प्राप्यते। तद्यथा या द्विपक्षा चतुष्पक्षा षट्पक्षा या निमीयते अष्टपक्षां दशपक्षां शालां मानस्य पत्नीमग्निगर्भ इवाशये इति। प्राचीनसंस्कृतसाहित्ये वास्तुशास्त्रीयतत्त्वानि एतान् उज्झित्वा पुराणेषु विशिष्य अग्निपुराणे, मत्स्यपुराणे, नारदपुराणे च वास्तुशास्त्रीयाः विषयाः अतिविस्तरेण उपलभ्यन्ते। एतेषु पुराणेषु प्रायः सर्वेपि वास्तुशास्त्रीयविषयाः सम्यक्तया प्रतिपादिताः वर्तन्ते, येषां पल्लवनं कालान्तरे समराङ्गणसूत्रधारप्रभृतिग्रन्थेषु प्रत्यक्षीक्रियते। रामायणमहाभारतयोः वास्तुशास्त्रीयप्रसङ्गानि। वाल्मीकिरामायणस्य अयोध्याकाण्डे 80तमे सर्गे बहूनां वास्तुशास्त्रीयपारिभाषिकसंज्ञानां वर्णनं विद्यते। तद्यथा अथ भूमिप्रदेशज्ञाः सूत्रकर्मविशारदाः स्वकर्माभिरताश्चराः खनकायन्त्रकास्तथा कर्मान्तिकास्थपतयः पुरुषाः यन्त्रकोविदाः तथा वर्धकयश्चैव मार्गिणो वृक्षतक्षकाः इति। अत्र भूमिज्ञः, प्रदेशज्ञः, शरः, खनकः, स्थपतिः, सूत्रकर्मविशारदः, तक्षकः, वार्धकिः, यन्त्रकोविद इत्यादयः विभिन्नेषु वास्तुशास्त्रीयकर्मसु कलासु वा दक्षाः परिगणिताः सन्ति। महाभारतकाले भारतीयवास्तुकलायाः पर्याप्तं विकासं समभवत्। इन्द्रप्रस्थनगरस्य तत्रस्थायाः राजसभायाः अप्रतिमनिर्मितिः वास्तुकलाया अत्युत्तमाञ्च स्वरूपं प्रकटयति। महाभारते षड्विधानां दुर्गाणाम् उल्लेखोऽस्ति। तद्यथा धन्वदुर्गं, महीदुर्गं, गिरिदुर्गं तथैव च।
मानुष्यदुर्गमब्दुर्गं वनदुर्गं च तानि षट् इति। पुराणेषु वास्तुशास्त्रीयस्वरूपम्। प्रायः समेषु पुराणेषु स्थापत्यकलायाः वर्णनं लभ्यते। तेषु वास्तु, शिल्प, चित्रकलानां बहवः महत्त्वपूर्णबिन्दवः क्वचित् विस्तरात् कुत्रचिच्च सङ्केतमात्रेण गोचरीक्रियन्ते। एतेषु पुराणेषु वास्तुशास्त्रीयदृष्ट्या सर्वाधिकं समृद्धं पुराणं मत्स्यपुराणं विद्यते। मत्स्यपुराणं। पुराणेषु मत्स्यपुराणे स्थापत्यविद्यायाः सर्वाधिकं व्यवस्थितं स्वरूपं प्राप्यते। अत्र प्रायः 10 अध्यायेषु वास्तुशास्त्रीयविषयाः अतिविस्तरेण गदिताः सन्ति। तत्र 250-तमे अध्याये, 53-अधिक-200-तमे अध्याये, 254th, 255th, 257th, 258th, 259th, 278th, 273rd एवं 292 तमे अध्याये वास्तुशास्त्रस्य चर्चा विद्यते। वास्तुभूतोद्भवनामके आदिमे 250-अधिक-200-तमे अध्याये वास्तुपुरुषस्य उत्पत्तिः, भूपरीक्षणम्, 81 वास्तुपदविन्यासः इत्यादि विषयाः वर्णिताः सन्ति। गृहमाननिर्णय इत्याख्येऽध्याये सर्वतोभद्र, नन्द्यावर्त, वर्धमानादि भवनानाम् उल्लेखोऽस्ति। अग्निपुराणम्। अग्निपुराणे वास्तुशास्त्रसम्बद्धाः प्रायः 16 अध्यायाः वर्तन्ते। एतेषु नगरवास्तुनः, प्रासादवास्तुनः, प्रतिमावास्तुनश्च विशिष्य वर्णनं प्रत्यक्षीक्रियते। पुराणेऽस्मिन् अन्यापेक्षया प्रतिमावास्तुकलायाः अतिविशदतया उल्लेखोऽस्ति। गरुडपुराणम्। गरुडपुराणे वास्तुविद्यासम्बन्धिविषयाणां बहुविस्तरेण 2 अध्याययोः विवरणम् उपलभ्यते। अत्र त्रिविधानाम् आवासीय-सैन्य-देवालयानां विस्तारपूर्वकं चर्चा विहिता अस्ति। अत्र 5 विधानां प्रासादानां वैराज, पुष्पक, कैलाश, मालिका, त्रिविष्टपानां विवरणञ्च प्राप्यते। स्कन्दपुराणम्। स्कन्दपुराणस्य 3 अध्यायेषु वास्तुशास्त्रीयाः विषयाः वर्णिताः सन्ति। तत्र वैष्णवमहेश्वरखण्डयोः कक्षमण्डपस्थानां निर्माणसम्बन्धिश्लोकाः वर्तन्ते। विष्णुधर्मोत्तरपुराणम्। वास्तुशास्त्रस्य सर्वाधिकं वर्णनं विष्णुधर्मोत्तरपुराणे अस्ति। तत्र प्रायः 40 अध्यायेषु वास्तु, प्रतिमा, चित्रकलानां विषयाः वर्णिताः दृश्यन्ते। पुराणेऽस्मिन् भूचयनस्य, भूपरीक्षणस्य, वास्तुपुरुषस्य च लक्षणं द्वितीये खण्डे 19 अध्याये तथा तृतीये खण्डे 93-तमेऽध्याये विद्यते। 64 वास्तुपदविन्यासः, भवनानां विभागश्च अध्यायेऽस्मिन्नेव वर्णितमस्ति। कौटिल्यम् अर्थशास्त्रम्। ग्रन्थेऽस्मिन् पुर, ग्राम, नगरादिवास्तूनाम् अत्यन्तं समृद्धं वर्णनं पदे पदे दरीदृश्यते। राज्ये ग्राम, नगर, दुर्गाणां निवेशः कथं कुत्र च कर्तव्यम् इत्यस्मिन् विषये महतीं चर्चाम् अकरोत् कौटिल्यः स्वग्रन्थे। तद्यथा ग्रामं क्रोशसीमानम् अन्योन्यारक्ष्यं निवेशयेत्, नदी, शैल, वन, गृष्टि, दरी, सेतुबन्ध, शाल्मली, शमी, क्षीर वृक्षान्तेषु सीन्नां स्थापयेत्। ग्रामं क्रोश, द्विक्रोश सीमानम् अन्योन्यारक्ष्यं निवेशयेत्। नदी, शैल, वन, गृष्टि, दरी, सेतुबन्ध, शाल्मली, शमी, क्षीर वृक्षान्तेषु सीम्नां स्थापयेत् इति। अर्थात् ग्रामस्य परिमाणम् 1 क्रोशात्मकं, 2 क्रोशात्मकं वा भवेत्। 2 ग्रामयोर्मध्ये तयोः सुरक्षार्थं सीमापि स्यात्। सीमायाः निर्धारणं प्रकृतिवशात् तत्र स्थितेन नदीतटेन, शैलेन, पर्वतेन, वनेन, गृष्टिना, दरीभिः, कन्दराभिः, सेतुबन्धेन वा स्यात्, उत कृत्रिमरूपेण शाल्मली, शमी, क्षीरवृक्षाणाम् आवल्या कर्तव्यम्। कौटिल्येन अभाषि यत् नगराणां सुरक्षार्थं दुर्गनिर्माणः कार्यः। नगराणां निर्माणात् प्राक् भूपरीक्षणं, भूचयनं, वास्तुपदविन्यास इत्यादि महत्त्वाधायि कार्याणि वास्तुमर्मज्ञैः क्रियन्ते स्म इत्यपि कौटिल्य अर्थशास्त्रस्य अध्ययनेन अवगम्यते। आगमशास्त्रीयग्रन्थाः। आगमग्रन्थेषु स्थापत्यविद्यायाः बहूनि तत्त्वानि समाविष्टानि सन्ति। विशिष्य शैवागमसिद्धान्तीयेषु ग्रन्थेषु वास्तुकलाया अङ्गभूतस्य प्रतिमाविज्ञानस्य नैकानां सिद्धान्तानां प्रतिपादनं वर्तते। कामिकागमे 60 अध्यायेषु मूर्तिकलायाः वास्तुशास्त्रस्य निरूपणं विद्यते। वस्तुतः पुराणापेक्षया आगमेषु वास्तुशास्त्रीयसिद्धान्तानां गभीरतया विवेचनमस्ति। मन्दिराणां नागरद्राविडवेसरप्रकाराः मूर्तये प्रयुक्ताः।
शुद्ध मिश्र संकीर्ण धातवः अवस्थाभेदात् मूर्तीनाञ्च सिञ्चत असिञ्चत अपसिञ्चत प्रकाराः इत्याद्यनेके विषयाः कामिकागमे अतिगभीरतया विवेचिताः दृश्यन्ते। करणागमेपि 12 अध्यायेषु क्रमशः वास्तुविन्यासविधिः, आद्योष्टकाविधिः, अधिष्ठानविधिः, गर्भन्यासविधिः, प्रासादलक्षणविधिः, प्राकारलक्षणविधिः, लिङ्गलक्षणविधिः, प्रतिमालक्षणविधिश्च इति एतेषां स्थापत्यविद्यासम्बन्धिविषयाणां साङ्गोपाङ्गं विवेचनं कृतं विद्यते। एतदतिरिच्य सुप्रभेदागमे, अंशुमद्भेदागमे, वैखानसागमे एवं अन्येष्वपि आगमग्रन्थेषु यत्र तत्र वास्तुशास्त्रीयतत्त्वानि प्रकीर्णितानि परिलक्ष्यन्ते। बृहत्संहितायां वास्तुशास्त्रीयबिन्दवः। आचार्यवराहमिहिरेण विरचितः बृहत्संहिता इत्याख्यः ग्रन्थः ज्योतिषशास्त्रस्य संहितास्कन्धान्तर्गतस्य अतिप्रथिततमः वर्तते। सर्वैः इदम् अवधेयं यत् वास्तुशास्त्रं ज्योतिषशास्त्रस्यैव संहितास्कन्धस्यान्तर्भूतम् अस्ति। इदमपि वक्तुं शक्यते यत् वास्तुशास्त्रीयतत्त्वानां समावेशः अध्ययनञ्च संहिताग्रन्थेषु क्रियते। अत एव वराहः वास्तुशास्त्रीयविषयाणां प्रतिपादनं स्वकीये बृहत्संहिता इत्याख्ये ग्रन्थे अकरोत्। ग्रन्थेऽस्मिन् वास्तुविद्याध्यायः, प्रासादलक्षणाध्यायः, प्रतिमालक्षणाध्यायः, वनसम्प्रवेशाध्यायः, प्रतिमाप्रतिष्ठापनाध्यायः इत्यादि भूयांसः वास्तुशास्त्रीयविषयाः प्रतिपादिताः सन्ति। भवननिवेशाय भूचयनं, भूपरीक्षणं, वास्तुपदविन्यासः, भवनानां द्वाराणां च परिमाणानि इत्यादि बहवः विषयाः अतिसम्यक्तया विवेचिताः सन्ति। गृहनिर्माणार्थं प्रयुज्यमानानां दारूणां चयनार्थं वनस्थानां स्पन्दन वास्तुशास्त्रीयस्वतन्त्रग्रन्थाः। डॉक्टर द्विजेन्द्रनाथ शुक्ल महोदयेन स्वकीये ग्रन्थे वास्तुशास्त्र हिंदू साइंस ऑफ आर्किटेक्चर वॉल्यूम 1 इत्यत्र केषाञ्चन वास्तुशास्त्रीयग्रन्थानां सूची प्रदत्ता अस्ति, या एवमस्ति: विश्वकर्मशिल्पं, विश्वकर्मप्रकाशः, विश्वकर्मवास्तुशास्त्रं, सनत्कुमारवास्तुशास्त्रं, समराङ्गणसूत्रधारः, युक्तिकल्पतरुः, अपराजितपृच्छा, वास्तुराजवल्लभः, प्रासादमण्डलं, राजसिंहवास्तुशास्त्रं, भुवनदीपः, बृहच्छिल्पशास्त्रं, मानसोल्लासः, मनुष्यालयचन्द्रिका, रूपमण्डलं, वास्तुविद्या, वास्तुरत्नावली, पौराणिकवास्तुशान्तिप्रयोगः, वास्तुमुक्तावली, वास्तुसङ्ग्रहः, वास्तुसारः। एतदतिरिच्य अन्येपि अप्रसिद्धाः वास्तुशास्त्रीयग्रन्थाः वर्तन्ते, येषां हरिकृष्णशास्त्रिणा संस्कृतवाङ्मयस्येतिहासे उल्लेखः कृतः। तद्यथा विश्वकर्मणः दीपार्णवः, भुवनदेवस्य अपराजितवास्तुशास्त्रं, सूत्रधारमण्डलस्य वास्तुमण्डलं, सूत्रधारनाथस्य वास्तुमञ्जरी, स्वामिब्रह्ममुनेः बृहद्विमानशास्त्रं, कृपारामस्य वास्तुचन्द्रिका, सुधाकरद्विवेदस्य पिण्डप्रभाकरश्च प्रमुखाः वास्तुशास्त्रीयग्रन्थाः। सम्प्रति केषाञ्चन महत्त्वपूर्णानां वास्तुशास्त्रीयग्रन्थानाम् अतिसंक्षेपेण परिचयः उपस्थाप्यते। विश्वकर्मवास्तुशास्त्रं। भारतीयस्थापत्यकलाया उच्चपदस्थप्रधानश्च ग्रन्थोऽयं विश्वकर्मणा 87 अध्यायेषु विभक्तोऽस्ति। ग्रन्थोऽयं 850 शततमे वर्षे तञ्जावूरुतः अनन्तभट्टारककृतया प्रमाणबोधिनी व्याख्यया सहितः वासुदेवशास्त्री NB गदेर महोदयाभ्यां प्रकाशितः। ग्रन्थेऽस्मिन् प्रथमद्वितीयाध्याययोः भगवतः महेश्वरात् विश्वकर्मणा वास्तुशास्त्रस्य ज्ञानावाप्तिप्रसङ्गो विद्यते। तृतीयचतुर्थयोः वास्तुनिर्माणात् प्राक् कालदिङ्निर्धारणविधिः, द्रव्यसङ्ग्रहनिरूपणञ्च निरूपितमस्ति। पञ्चषष्ठाध्याययोः वर्ण, स्पर्श, रस, गन्धादिलक्षणैः भुवः उत्तम मध्यम अधमादिभेदनिरूपणं, ऐशान्यां पश्चिमायां वा इष्टिकास्थापनात् गर्भे मञ्जूषास्थापनाच्च भूमिग्रहणविधेः निरूपणं वर्तते। पञ्चषष्ठाध्याययोः वर्ण, स्पर्श, रस, गन्धादिलक्षणैः भुवः उत्तम मध्यम अधमादिभेदनिरूपणं, ऐशान्यां पश्चिमायां वा इष्टिकास्थापनात् गर्भे मञ्जूषास्थापनाच्च भूमिग्रहणविधेः निरूपणं वर्तते। सप्तमात् दशमाध्यायपर्यन्तं 12 विधग्रामाणां लक्षणं, जातिवर्णाधिवासः, वास्तुनिर्माणे प्रयुक्तानां परमाणु, व्रीहि, अंगुल, वितस्त्यादिमानानां स्वरूपं, खेट, खर्वट, घोषादिभ्यः भूमिलक्षणं,
निगम स्कन्धावारप्रभृतिसप्तानां नगराणां स्वरूपं नगरवास्तुपदविन्यासः पददेवताः गिरिदुर्ग वनदुर्ग जलदुर्गप्रभृतीनां 12विधदुर्गाणां च स्वरूपं वर्णितमस्ति। 11 चतुष्पञ्चाशत् अध्यायं यावत् राजप्रासाद दुर्गदेवप्रासादानाम् अतिविस्तरेण वर्णनमुपलभ्यते। एतेषु अध्यायेषु आदौ मन्दिरवास्तुनः विचारः, ततः राजप्रासादस्य निर्माणाय दिङ्वास्तुपदनिर्धारणं, विमानहर्म्यादिबृहद्भवनानां स्वरूपं, पूर्वभवनलक्षणं, देश्य पौरेति द्विप्रकारकन्यायशालालक्षणं, सिंहासनलक्षणं च, द्विविधभाण्डागारकोशागारलक्षणम्, आयुधपुस्तकभोजनशय्या वसन् मृग वाजि हस्ति महाविशेषादि विविधशालानां स्वरूपं, लक्ष्मी गान्धर्व विश्वकर्म वैषणकप्रभृति द्वाराणां लक्षणं, शिलाकाष्ठादिभिः निर्मितानां विविधैः आकृतिभिः उत्कीर्णितानां तोरणानां स्वरूपं, मंचभद्र बोधिभद्र वाजिभद्र प्रभृतीनाम् अधिष्ठानानां निरूपणं, विविधतलावच्छिन्नानां गोपुराणां लक्षणं, वापी तटागादिस्वरूपं, गवाक्ष पताकादि विभिन्नानां प्रासादालङ्काराणां स्वरूपं, विचित्राकाराणाम् अर्गलादीनां लक्षणम् इत्यादि नैके विषयाः वर्णिताः दृश्यन्ते। मानसारः प्रसन्नकुमाराचार्येण सम्पादितस्य मानसारस्य लेखकविषये कालविषये किमपि स्पष्टं नास्ति। ग्रन्थस्यास्य हस्तलिखितस्य प्रथमं सम्पादनं प्रसन्नकुमारेणैव मानसार एन् आर्किटेक्चर् एण्ड् स्कल्प्चर् इति ग्रन्थनाम्ना अकारि। मानसार इति शब्दः ग्रन्थे 3 अर्थेषु प्रयुक्तः। प्रथमं लेखकस्य नाम, द्वितीयं मापनस्य सारं गूढं तत्त्वं ज्ञातुं शक्यः कश्चन वास्तुविद् शिल्पी वा, एवं तृतीयम् असौ ग्रन्थः यस्मिन् मापनविधयः उल्लिखिताः सन्ति। मानसारे 70 अध्यायाः सन्ति। अत्र 40 अध्यायेषु भवननिवेशस्य नगरनिवेशस्य च वर्णनमस्ति। ततः 10 अध्यायेषु राजकीयवस्तूनां वर्णनं वर्तते। ततः अन्तिमेषु 20 अध्यायेषु सनातन जिन बौद्धमूर्तीनां लक्षणानि निरूपितानि विद्यन्ते। मयमतं प्रसिद्धेषु प्राक्तनेषु वास्तुशास्त्रीयग्रन्थेषु अयं मयमतं दक्षिणभारतीयस्थापत्यकलायाः प्रामाणिकः प्रतिपादकग्रन्थो विद्यते। सम्भाव्यते यद् अस्य ग्रन्थस्य निर्माणं चोलसाम्राज्यकाले बभूव। ग्रन्थोऽयं द्राविडपरम्पराम् अनुसृत्य प्रणीतानां ग्रन्थानाम् उपजीव्योऽस्ति। मयमतस्य प्रथमप्रकाशनं 11-19 शततमे क्रैस्ताब्दे अनन्तशयनसंस्कृतग्रन्थावलीशृङ्खलायां गणपतिशास्त्रिणः सम्पादने अभवत्। 97-19 शततमे इन्दिरागान्धी नेशनल् सेण्टर् फार् दि आर्ट्स् संस्थया मोतीलाल बनारसीदास प्रकाशनेन सह सम्मिल्य अस्य ग्रन्थस्य आङ्ग्लानुवादेन सहितं प्रकाशनं कृतम्। ग्रन्थेऽस्मिन् 36 अध्यायाः सन्ति। ग्रन्थादौ मर्त्यामर्त्यवासभेदाभ्यां वस्तु वास्तु इति द्विविधा संज्ञा प्रदर्शिता, अर्थात् अमर्त्यस्य स्थानं वस्तु एवं मर्त्यस्य स्थानं वास्तु इति। ग्रन्थानुसारेण भूमिः प्रासादः यानं शयनं च इति चतुर्विधं वास्तु भवति। ग्रन्थानुसारेण भूमिः प्रासादः यानं शयनं चेति चतुर्विधं वास्तु भवति, यत्र भूमेरेव प्राधान्यं वर्तते। तद्यथा भूमिप्रासादयानानि शयनञ्च चतुर्विधं भूरेव मुख्यवास्तु स्यात् तत्र जातानि यानि हि इति। ग्रन्थेऽस्मिन् आदि 10 गृहभूमिविषयकवर्णनं, 11 30 भवननिर्माणसम्बन्धिविषयाः तथा अन्तिमेषु 6 अध्यायेषु वाहनशयनप्रतिमावास्तूनां वर्णनम् उपलभ्यते। विश्वकर्मप्रकाशस्य संक्षिप्तपरिचयः। विश्वकर्मप्रकाशस्य कर्ता विश्वकर्मा एव। ग्रन्थोऽयं विश्वकर्मणा रचितेषु ग्रन्थेषु लघुतमः वर्तते। ग्रन्थेऽस्मिन् 14 अध्यायाः सन्ति। आदौ प्रथमे भूम्यादिलक्षणाध्याये वास्तुपुरुषोत्पत्तिः, शुभाशुभभूमिलक्षणं, भूपरीक्षणम्, उत्खननं, वास्तुपुरुषदेवादिपूजनं, राहोः दिक्वारकुक्षिज्ञानं, शुभाशुभशकुनानि इत्येते विषयाः वर्णिताः सन्ति। द्वितीये समगृहादिनिर्माणाध्याये भूप्लवस्य फलं, गृहनिर्माणार्थं शुभाशुभकालविचारः, आयादिसाधनं, वास्तुशास्त्रीयमेलापकविचारः, भवनानां विस्तृतिः, उच्छ्रित्यादिमानप्रमाणं, वीथिका भित्तिद्वारादिप्रमाणानि, वाताख्य यमसूर्यादि 5 विधद्विशालगृहाणां प्रकाराः, लक्षणानि च हिरण्यनाभ सुक्षेत्रादि 3 शालगृहाणां प्रकाराः, लक्षणानि च नन्द्यावर्त वर्धमानादि 4 शालगृहाणां प्रकाराः,
लक्षणानि च वर्णितानि सन्ति। तृतीये गृहवास्तुकालनिर्णयाध्याये अतिविस्तरेण गृहारम्भस्य शुभाशुभमुहूर्तं विचारितमस्ति। अत्र न केवलं गृहारम्भाय शुभनक्षत्रतिथिवारादिविवेचनं कृतं विद्यते, अपि तु गृहारम्भकाले यामित्र उपग्रहदोष लत्ताकुलिककालवेलानां विचारोऽपि विधीयते। ततः 100-200-सहस्रवर्षावधिकानां गृहाणां योगा गृहनिर्माणकुण्डल्यां 12 भावेषु आशुविनाशी परहस्तगत दग्धादिगृहाणां योगाश्च ग्रहाणां स्थितिवशात् फलानि विचारितानि सन्ति। चतुर्थे गृहादिनिर्माणाध्याये नृपं मन्त्री सेनापति प्रभृति विशिष्टानां सामान्यानां च शय्या आसनादिपरिमाणानि 14 विधग्रहाणां प्रकाराः अंगुल हस्त यव योजनादिपरिमाणानां स्वरूपं शिलान्यासादिविषयाः गोचरीक्रियन्ते। पंचमे शिलान्यासाध्याये 64-81 वास्तुपदचक्रविन्यासः, शल्यज्ञानविधिः, वास्तुपदे विद्यमानानां ब्रह्मादिदेवानां कलश नवग्रहादीनां च पूजनं, वास्तुआदिदेवेभ्यः बलिदानविधिः, दिक्साधनं, शिलान्यासविधिः, नन्दा जया रिक्तादिशिलानां महापद्म शंख विजयादिस्तंभानां च स्थापनम् इत्यादि विषयाः वर्णिताः सन्ति। षष्ठेऽध्याये प्रासादनिर्माणाख्ये प्रासादस्य देवमन्दिरस्य निर्माणाय योग्यभूमिकथनं, प्रासादनिर्माणफलं, निर्माणाय प्रशस्ताः शिलाः, प्रासादस्य अवयवानां परिमाणानि, विविधप्रासादानां लक्षणानि, लिंग पीठिका मंडपादीनां लक्षणानि इत्यादि विषयाः विद्यन्ते। सप्तमे द्वारनिर्माणाध्याये आदौ द्वारविन्यासस्य 15 मतानि निरूप्यन्ते। ततः द्वारस्य शाखायाश्च निर्माणे शुभाशुभकालविवेचनं, प्रथमस्तम्भस्थापनं, दिक्साधनम् एवं द्वारवेधादिविषयाः निरूपिताः वर्तन्ते। अष्टमेऽध्याये जलाशयकरणम् इत्याख्ये जलाशयस्य आकृति प्रतिष्ठा मुहूर्त परिमाणानि च व्याख्यायितानि दृश्यन्ते। नवमे वृक्षच्छेदनम् इत्याख्येऽध्याये सर्वप्रथमं वर्णवशात् योग्यायोग्यवृक्षचयनं, ततः वृक्षच्छेदनं, काष्ठच्छेदनं च वर्णितमस्ति। ततः वृक्षकाष्ठच्छेदनस्य मुहूर्तः, काष्ठदोषास्तत्फलानि च प्रतिपादितानि सन्ति। दशमेऽध्याये नवगृहप्रवेश इत्याख्ये आदौ गृहप्रवेशार्थं मुहूर्ताः, ततः बलिपूजनादिविधिः वर्णितोऽस्ति। ततः परं गृहप्रवेशकाले विविधनक्षत्रतिथिलग्नराशीनां फलानि, लग्नशुद्धिः, सप्तशलाकाचक्रं, ताराबलचक्रं च विचार्यते। तदनु गृहप्रवेशकालिककुण्डलीवशात् ऐश्वर्यप्रदायि शुभयोगानां, भार्यानाशकाद्यशुभयोगानां च विचारः क्रियते। ततः परं शय्यासनादीनां लक्षणैः सह तेषां परिमाणानि, शुभाशुभफलानि च निरूपितानि वर्तन्ते। अन्ते देहलीपूजन, दक्षिणा, दान, विप्रबन्धु, भोजनादीनां विचारः कृतोऽस्ति। एकादशे दुर्गनिर्माणाध्याये 10 विधदुर्गाणि, तेषु गृहद्वारयोः निर्माणं, कोटिस्वामिनोः नक्षत्रवशात् शुभाशुभफलं च निरूपितमस्ति। ततः परम् उत्पादिशमनाय शान्तिकर्म, बलिकर्म, दुर्गमध्ये कीलारोपणं, विविधमन्त्रजपश्च निरूप्यते। द्वादशे शल्यनिर्माणाध्याये शल्यज्ञानविधिः, शल्यभेदाः, शल्योद्धारपद्धतिः, शल्योद्धारमुहूर्ताश्च प्रतिपादिताः सन्ति। तदग्रे नन्दादिशिलानां निर्माणं, स्थापनं च वर्णितमस्ति। तदनु शिलास्थापनमुहूर्ताः, शल्योद्धारकर्मणः फलानि, आचार्येभ्यः दक्षिणादानादि च निरूपितमस्ति। त्रयोदशे राजभवनवेधनिर्णयाध्याये आदौ गृहाणाम् अन्धकादिवेधलक्षणानि, 16 विधानाम् अधमगृहाणां फलानि च वर्णितानि सन्ति। ततः परं गृहात् बहिस्थानां 10 विधवेधानाम् इतरदोषाणां च लक्षणानि, तत्फलं च अत्र प्रत्यक्षीक्रियते। अन्तिमे चतुर्दशेऽध्याये द्विजातिवेधाख्ये विविधगृहवेधानां विचारः, गृहं पुरतः शुभवृक्षाः, ग्रामेषु नगरेषु च पताका सर्ववर्णध्वजस्तम्भस्थापनस्य वर्णनं विद्यते। ग्रन्थान्ते वास्तुशास्त्रस्य परम्परा उल्लिखिता अस्ति। इत्थम् एतेषु 14 अध्यायेषु ग्रन्थोऽयं विभक्तोऽस्ति। वास्तुशास्त्रीयविविधाचार्याणां परम्परा। विश्वकर्म मयासुरौ। ऋग्वेदे 2 सूक्तयोः विश्वकर्मणः विवेचनं वर्तते। तयोः ऋषिः विश्वकर्मा भौवनः एवं देवता विश्वकर्मा वर्तते। ब्रह्माण्डस्य निखिलविश्वस्य वा कर्तृत्ववशात् परब्रह्मण एव विश्वकर्मा इति संज्ञा विहिता। रामायणपुराणादीनाम् अवलोकनेन विश्वकर्मा कश्चन देवस्थपतिरूपेण प्रतिष्ठितो दृश्यते। वाल्मीकिरामायणे सुन्दरकाण्डे लङ्कायाः शोभाप्रसङ्गे प्रतिपादितमस्ति यत् पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानाम् इवाकाशे ददर्श हनुमान् कपिः इति।
अर्थात् विश्वकर्मणा निर्मितां राक्षसेन्द्रेण रावणेन पालितां च लङ्कानगरीं हनुमान् प्लवमानाम् इव ददर्श। अन्ये वास्तुशास्त्रीयाचार्याः मत्स्यादिपुराणेषु वास्तुशास्त्रीयविविधग्रन्थेषु च वास्तुशास्त्रीयाचार्याणां परिगणना कृता विद्यते, येन भारते वास्तुशास्त्रस्य समृद्धपरम्परायाः बोधः भवति। मत्स्यपुराणे वास्तुशास्त्रस्य 18 आचार्याः वर्णिताः सन्ति। तद्यथा भृगुरत्रिर्वसिष्ठश्च विश्वकर्मामयस्तथा नारदो नग्नजिच्चैव विशालाक्षः पुरन्दरः ब्रह्मा कुमारो नन्दीशः शौनको गर्ग एव च वासुदेवो निरुद्धश्च तथा शुक्रो बृहस्पतिः 18 विख्याताः शिल्पशास्त्रोपदेशकाः इति। निष्कर्षः। इत्थं पाठ्यांशेऽस्मिन् भवता वास्तुशास्त्रस्य ऐतिह्यपरिचयं लब्धम्। इदमत्र अवधेयं यत् वास्तुशास्त्रस्य मूलं वेदेषु गृह्यसूत्रादिवैदिकसाहित्येषु एव उपलभ्यते। एवम् अस्य वास्तुशास्त्रस्य तत्त्वानि यत्र तत्र प्रकीर्णतया एतेषु उपलभ्यन्ते। तदनु रामायण महाभारत पुराणादिषु च वास्तुशास्त्रस्य तत्त्वानि उपलभ्यन्ते। ततः आगमग्रन्थेषु अपि वास्तुशास्त्रस्य विविधाः विषयाः विस्तरेण प्रतिपादिताः सन्ति। वास्तुशास्त्रीयप्रमुखग्रन्थेषु विश्वकर्मवास्तुप्रकाशः, मानसारः, मयमतम् इति वर्तन्ते, येषु वास्तुशास्त्रीयविषयाः गभीरतया उपलभ्यन्ते। तेषु मुख्यशास्त्रेषु उपलभ्यमानानां विषयाणां पाठेऽस्मिन् संक्षिप्ततया परिचयः उपस्थाप्यते। ततः पत्रस्य यः प्रमुखः ग्रन्थः विश्वकर्मप्रकाशः, तस्यापि विषयाः अति संक्षिप्ततया पाठ्यांशेऽस्मिन् उपस्थापिताः सन्ति। अन्ते वास्तुशास्त्रीयाचार्याणां विशिष्य विश्वकर्मामयासुरयोः वर्णनम् अथ च तयोः रामायणमहाभारतादिषु यः उल्लेखः तस्यापि वर्णनम् अत्र विद्यते। इत्थम् अयं पाठ्यांशः वास्तुशास्त्रस्य समग्रम् ऐतिह्यस्वरूपं संक्षिप्ततया प्रस्तौति। धन्यवादः।